त्वत्सेवोत्क सौभरीर्नाम पूर्वं कालिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोगलोले तार्क्ष्यं साक्षादैक्षताग्रे कदाचित् त्वद्वाहं तं सक्षुधं तृक्षसूनुं मीनं कञ्चित् जक्षदं लक्षयन् सः तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मुक्ता तस्मिन् काले काळीयक्ष्वेलदर्पात् सर्पाराधे कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्भोजभाजा पक्षक्षिप्त तद्दुरापं पयोगात् घोरे तस्मिन् सूरजा नीरवासे तीरे वृक्षा विक्षताक्ष्वेलवेगात् पक्षीव्राता पेदुरप्रेपदन्दः कारुण्यार्द्रं त्वन्मनस्तेन जातम् काले तस्मिन्नेकदा सीरपाणिं मुक्त्वा याते यामुनं काननान्दम् त्वय्युद्धामग्रीष्म भीष्मोष्मतप्ताः गोपाला व्यापिबन् क्ष्वेलतोऽयम् नश्यज्जीवान् विच्युतान् श्मातलेतान् विश्वान् पश्यन्नच्युत त्वं दयार्द्रः प्राप्योपान्तं जीवयामासि तत्राक् पीयूषाम्भो वर्षिभिः श्रीकटाक्षैः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः गावश्चैवं लब्धजीवाक्षणेन स्फीतानन्दा त्वां च दृष्ट्वा पुरस्तात् त्रागावव्रू सर्वतो हर्षबाष्पम् व्यामुञ्जन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो न शरीरे भूयस्यन्द काचिदानन्दमूर्छा आश्चर्योऽयं क्ष्वेलवेगो मुकुन्देति उक्तो गोपैर्नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवानपि त्वं मुक्तापाङ्गैरस्तरोगान् तनोषि तादृक्भूतस्पीदकारुण्यभूमा रोगात्पाया वायुगेहाधिवासा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।